व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अमलान श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यमिति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः। एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः यथा जानन्ति यत् महाभाष्यस्य चतुर्थाध्यायस्य प्रथमपादस्य द्वितीयाह्निकस्य व्याख्यानं चलति। अद्य अन्तर्वत्पतिवतोर्नुक् इति सूत्रस्य व्याख्यानं भवति। एतस्य सूत्रस्य तात्पर्यं व्याख्यानं च काशिकाकारेण यद्विहितं तद्रीत्या किञ्चिदुच्यते। प्रकृतिर्निपात्यते नुगागमस्तु विधीयते एवं अत्र वर्तते। अर्थात अंतर्वत् पतिवतोः अत्र नुग् भवति ङीप् च प्रत्ययः। अतः स्वच ङीप् प्रत्ययः नकारान्तात् तत्त्वेव सिद्धः। निपातन सामर्थ्याच्च विशेषे वृत्तिर्भवति। तात्पर्यं किमस्ति यत् नकारान्तत्वादेव ङीप् पूर्वं सिद्धः वर्तते, किन्तु अत्र निपातन सामर्थ्यात् विशेषे वृत्ति अर्थात अंतर्वत् प्रतिवतोः अत्र नुगागमः भवति ङीप् च प्रत्ययः संयोगशिष्टः भवति। तात्पर्यम् अत्र विशेषे वृत्तिर्भवति। वृत्तिर्नाम अत्र प्रत्ययकार्यं भवति इत्यर्थः। अत्र अंतर्वत् इति शब्दस्य प्रयोग अर्थः कः वर्तते? अंतर्वत् इति शब्दस्य अर्थः भवति गर्भसंयोगे। अंतर्वत् इत्यर्थः गर्भसंयोगः अर्थात गर्भिणी या स्त्री भवति तस्य कृते अथ च एवं पतिवती भवतु अर्थात पति संयोगम या तत्र प्राप्नोति। एवं अत्र अंतर्वत् इत्यनेन गर्भिण्याः पतिवत्यनेन भर्तृ संयुक्तायाः स्त्रियः ग्रहणं भवति। एवं एतस्य तात्पर्यं वर्तते। तो पतिवती इति गर्भ भर्तृ संयोग इत्येव लिखितमस्ति। गर्भ भर्तृ संयोगे अंतर्वत् पतिवत् इति गर्भ भर्तृ संयोग इत्युक्तम्। अर्थात गर्भ संयोगे पति संयोगे इत्यर्थः। हेतु न भवति अन्यत्रस्यां शालायां विद्यते अन्यत्र अंतरस्यां शालायां विद्यते अत्र न भवति। यद्यपि अंतर्वत् शब्दः अत्र वर्तते किन्तु अत्र गर्भ संयोग विषये नास्ति। अतः पतिमती पृथ्वी इति भवति। पतिमती पृथ्वी इति भवति। अत्र अंतर्वत् इति मतुप् निपात्यते। अंतर्वत् इत्यात्र मतु अन्तः अस्ति अस्य इति अंतर्वत् अत्र मतु प्रत्ययस्य निपातनं वर्तते। वत्वम् अत्र सिद्धं भवति। पतिवत् इति वत्वं निपात्यते मतु सिद्धः वर्तते। एवं उभयोः पतिवत् अंतर्वत् इत्यनयोः सिद्धिप्रकारः। अंतर्वर्तिनी गर्भिणी अत्र अंतर्वर्तिनी गर्भिणी इत्यत्र अंतर्वत् इत्यस्मात् शब्दात् अत्र ङीप् प्रत्ययः अनेन सूत्रेण नुगागमश्च भवति। नुग् यदि कित् वर्तते अतः अत्र अन्त्यावयवः अंतर्वत् शब्दस्य भवति। तेन अंतर्वत्नी गर्भिणी इति भवति। एवं पतिवत्नी जीवपतिः एव जीवति पतिः यस्य इति जीवपतिः एव रूपेण। तो अंतर्वत् पतिवतोस्तु मतुवत्वे निपातनात् अंतर्वत् पतिवत् इत्यत्र मतुप् एवं वत्वं निपातनात् भवति। अर्थात अंतर्वत् इत्यत्र निपातनात् मतुप् भवति, पतिवत् इत्यत्र निपातनात् वत्वं भवति।
यदि अंतर्वत इत्यत्र तु वत्वं स्वतः प्राप्तः मातुभ्यास्मतुर्वयवादिभ्यः दुग्धत्वात् तत्र प्राप्तिरस्ति। किन्तु पतिमत इत्यत्र पतिमान इति पतिमति इति स्यात्। अत्र वकारः न भवितुमर्हति, अतः निपातनात् भवति। किन्तु मतुप् अत्र भवितुमर्हति, अंतर्वति मतुप् न भवितुमर्हति। एवं रीत्या अंतर्वत्नी प्रतिवत्नी इत्यत्र अंतर्वत इत्यत्र मतुप् पतिवत इत्यत्र वत्वं निपातनात् एव भवति इति वक्तव्यम्। गर्भिण्यां जीवपत्यां च वाच्छन्दसि तुनुग् विधिः। गर्भिण्यां जीवपत्यां या गर्भिणी वर्तते, यस्य पतिः जीवति एवं भूता या काचन वर्तते, तस्य वेशे अंतर्वत्नी पतिवत्नी इति प्रयोगः भवति। सान्तर्वत्नी देवानुशयित, सान्तर्वती देवानुपैत, पतिवत्नी तरुणवत्सा, पतिवती तरुणवत्सा एवं रूपेण अत्र एते प्रयोगाः अत्र दत्ताः सन्ति। इत्थम् अत्र काशिकग्रन्थे एतत् सूत्रस्य व्याख्यानं जातमस्ति। भाष्यकारः अत्र तथैव विचारं विदधाति। या एवं वक्तव्यं, भाष्यकारस्य विचारमादाय काशिकाकारः तादृशं व्याख्यानं कृतवान्। अतएव अत्र वार्तिकं वर्तते अंतर्वत् पतिवदिति गर्भभर्तृसंयोगे इति वार्तिकम्। अंतर्वत् पतिवत् इति गर्भभर्तृ संयोगे इति वक्तव्यम्। अर्थात अंतर्वत् शब्दात् गर्भ संयोग विषये, तत्र पतिवत् इति शब्दात् भर्तृ संयोग विषये अत्र ङीप् प्रत्ययः अनुगागमश्च भवति एवं रूपेण वक्तव्यम्। इयमाभूत् प्रथते त्वया पतिमती पृथिवी अत्र न भवति। अत्र ङीप् तु भवति उगतस्य इति सूत्रेण, किन्तु नुगागमः नगाम तत्र अत्र संयोगशिष्टः अत्र अनुगागमः न भवति। प्रत्यय त्वया पतिमती पृथिवी इत्यत्र। एवं अत्र अथ अन्तः शब्दस्य अगर्भ संयोगे किं प्रत्युदाह्रियते। अर्थात एवं भूतः अन्तः शब्दः कुत्र प्रयुक्तः वर्तते यत्र अगर्भ संयोगे तस्य प्रयोगः भवति। अतः उदाहरणमत्र भाष्यकारः स्वयं ददाति। अन्यतरस्यां शालायाम् अस्ति, अत्र अंतर शब्दस्य प्रयोगः वर्तते, किन्तु अत्र अगर्भ संयोग विषय वर्तते अंतरस्यां शालायाम् इति। किं पुनः कारणं वाक्यमेव उदाह्रियते न पुनः मतुप्। अत्र केवलं वाक्यम् अंतरस्यां शालायां इति वाक्यं वर्तते, मतुवन्तस्य प्रयोगः नास्ति। तस्य प्रयोगस्य तत्र उदाहरणं दातव्यम् अस्ति। उच्यते अस्ति सामानाधिकरण्ये मतु विधीयते। यदा अस्ति इत्यनेन सामानाधिकरणं तत्र यथा धनम् अस्ति अस्य, धनम् अस्ति एवं रूपेण अस्ति पदेन तस्य सामानाधिकरणं वर्तते। अतः अत्र धन शब्देन मतु सति धनवान् इति प्रयोगः संजायते। न च अत्र अर्थि सामान्य, अत्र अस्ति न सामानाधिकरणं नास्ति अंतर इति शब्दस्य, अतः तत्र न भवितुमर्हति। अंतर्वतीति नुगागम एव प्रत्युदाहरणीयः इति तात्पर्यम्। अग्रे तावत् विचारः भवति। यहापि तर्हि न प्राप्नोति अंतर्वत्नी, अर्थात अंतर्वत्नी गर्भिणी इत्यत्रापि न प्राप्नोति। यतोहि अत्रापि अंतर्वत शब्दे अस्ति न सामानाधिकरणं नास्ति। अन्तः अस्ति अस्य एवं रूपेण तत्र न भवति। एवं तर्हि अंतर्वत् प्रतिवतोस्तु मतुवत्वे निपातनात्, अतएव अंतर्वत शब्दात् मतु प्रत्ययः न भवितुमर्हति। कथम्? अस्ति सामानाधिकरण्य अभावात् तत्र न भवितुमर्हति, किन्तु वत्वं भवितुमर्हति। एवं पतिवत शब्दे मतु तु भवितुमर्हति, क्योंकि पति शब्देन अस्ति न सामानाधिकरणं भवितुमर्हति, किन्तु तत्र इकारान्तत्वात् तत्र मतु तत्र वत्वापत्तिः न भवतु, वत्वं न भवितुमर्हति। अतएव अत्र अंतर्वत् इति मतुप् निपात्यते, वत्वं सिद्धं। पतिवदिति वत्वं निपात्यते, मतुप् सिद्धः। एवं रूपेण अत्र अंतर्वत् पतिवतोस्तु मतुवत्वे निपातनात् इत्यस्य वार्तिकस्य व्याख्यानं भगवता भाष्यकारेण विहितम्। अत्र प्रश्नः भवति, किं सर्वेषु उभयोः सामान्येन एतद् विधानं वर्तते? यथा उभयोः अर्थयोः
गर्भिणी अर्थेपि अंतर्वत्नी इति शब्दस्य प्रयोगः, पतिवत्नी इति शब्दस्य प्रयोगः। एवं जीवपति विषयेपि उभयोः प्रयोगः किम् एवं नास्ति। गर्भिण्यां जीवपत्यां च एतस्मिन् विषये अर्थात क्रमशः तत्र अंतर्वत्नी इति शब्दस्य गर्भिणी विषये प्रयोगः, पतिवती पतिवत्नी इत्यस्य जीवपति विषये तत्र प्रयोगः। एतस्मिन् विषये वाचच्छन्दसि नुक् भवेत्, वाच्छन्दसि नुक् वक्तव्यः, अर्थात छन्दसि विषये नुक् वैकल्पिकः वर्तते। देवसान्तर्वती देवानुपैत् इत्यपि भवति, सान्तर्वत्नी देवानुपैत्, तत्र उभय प्रयोगः वर्तते। एवं पतिवती तरुणवत्सा इति नुकं विनापि प्रयोगः, पतिवत्नी तरुणवत्सा इत्यत्र सनुक् प्रयोगः। एवं रूपेण अत्र विचारः सञ्जातः। तो यह विचारः वार्तिकानाम् उपरि सञ्जातः। तानि सर्वाणि वार्तिकानि अत्र कारिकारूपं धारयन्ति। अंतर्वत् पतिवतोस्तु मतुवत्वे निपातनात् गर्भिण्यां जीवपत्यां च वाचच्छन्दसि नुक् भवेत् एवं रूपेण प्रतिपादितम्। अग्रे तावत् सूत्रं वर्तते पत्युर्नो यज्ञसंयोगे इति सूत्रम् अत्र भूयान् विचारः वर्तते। एतस्मिन् विषये काशिकाकारः एतस्य पूर्वं व्याख्यानं वदति। स कथयति पतिशब्दस्य नकारादेशः स्त्रियां विधीयते, घी प्रत्ययस्य नकारान्तत्वादेव सिद्धः यज्ञसंयोगे। अतः पत्युर्नो यज्ञसंयोगे पतिशब्दस्य नकारान्तादेशः भवति। अथ च घी प्रत्ययः भवति। घी प्रत्ययः अत्र स्त्रियां नकारादेशः अनेन सूत्रेण विधीयते। घी प्रत्ययः नकारान्तत्वादेव अत्र सिद्धः भवति। कदा? यज्ञसंयोग विषये। यज्ञेन संयोगः इति यज्ञसंयोगः, यज्ञेन यस्य संयोगः भवति स यज्ञसंयोगः कथ्यते। अर्थात यज्ञसाधनत्वात् फलगृहीतृत्वाद् वा यजमानस्य पत्नी, यज्ञसाधनत्वात् यज्ञफलग्रहीतृत्वात्, यज्ञफलस्य ग्रहणकर्ता यथा यजमानः भवति तथैव यज्ञफलग्रहणकर्ता कर्त्री पत्नी अपि भवति। अतः यज्ञ तत्र पत्नीं विना यज्ञकार्यं न कर्तुं शक्यते इति कृत्वा तत्र यज्ञसाधनत्वमपि पत्न्याः भवति। तो यज्ञसाधनत्वात् फलग्रहीतृत्वात् वा यजमानस्य पत्नी अत्र भवति, यज्ञसंयुक्तं प्राप्नोति। अतः पत्नीवाचं यच्छ एवं रूपेण अत्र प्रयोगः जायते। यज्ञसंयोग इति किं? ग्रामस्य पतिरियं ब्राह्मणी, अत्र ग्रामस्य पतिरियं ब्राह्मणी, अत्र यज्ञसंयोगः नास्ति इति कृत्वा अत्र पतिशब्दस्य ही प्रयोगः भविष्यति। ग्रामस्य पतिः इयं ब्राह्मणी, ग्रामपतिः ब्राह्मणी एवं रूपेण अत्र भवति। अतएव कदाचित् वर्तमानकाले तत्र राष्ट्रपतिः इति शब्दविषयेपि काचन चर्चा पूर्वं सञ्चालिता बहुभिः विज्ञैः। तत्र राष्ट्रपत्नी इति भवतु वा राष्ट्रपतिः इति भवतु वा अनेके तत्र तर्काः तत्र समागताः, किन्तु शास्त्रम् अत्र कथयति राष्ट्रस्य पतिः राष्ट्रपतिः इत्यत्र यः पतिशब्दः वर्तते सः स्वामिवाची वर्तते। अनया तत्र तस्य यज्ञसंयोगत्वं नास्ति इति कृत्वा तत्र राष्ट्रपतिः इत्येव शब्दः न्याय्यः, राष्ट्रपत्नी इति शब्दः न्याय्यः नास्ति। कश्चन राष्ट्रपतिः पुरुषः स्यात्, तस्य काचन स्त्री भवेत्, तत्र यज्ञ विषये तस्यापि स्थितिः स्यात् इति कृत्वा तत्र राष्ट्रपत्नी इति शब्दस्य प्रयोगः कथमपि भवितुमर्हति। किन्तु अत्र यथा अतएव अत्र काशिकाकारः ग्रामस्य पतिः इयं ब्राह्मणी इति रीत्या तस्य समाधानं स्वतः एव दत्तं वर्तते। तत्र प्रश्नः भवति कथं वृषलस्य पत्नी, अत्र तु वृषलस्य तत्र यज्ञाधिकाराभावात् तत्र यज्ञसंयुक्तता न भवितुमर्हति, तर्हि कथं वृषलस्य पत्नी इति प्रयोगः? उच्यते उपमानात् भविष्यति। उपमानात् भविष्यति इत्यस्य किं तात्पर्यम्?
उपमानात् भविष्यति इत्यस्य तात्पर्यमस्ति यत् यथा तत्र कश्चन द्विजातिः तस्य पत्नी तत्र यज्ञसंयुक्तं प्राप्नोति, यज्ञसम्बन्धिकार्यं विदधाति, तदवत् इयमपि यानि यज्ञसम्बन्धीनि उपकरणानि तानि तत्र एकत्रीकरोति, तत् सेवादिकं विदधाति इति कृत्वा सापि तदवत् भवति इति रीत्या तस्यापि पत्नी इति व्यवहारः, वृषभस्य पत्नी इति व्यवहारः भवति। अतः उपमानात् भविष्यति। एवं रूपेण अत्र काशिकाकारः व्याख्यातवान्। अत्र एतस्मिन् विषये किं चिन्तनं, कीदृशं चिन्तनमस्ति भाष्यकारस्य, तद्विषये किञ्चित् उच्यते। पत्युर्नो यज्ञसंयोगे, यज्ञसंयोग इत्युक्ते तत्र इदं न सिद्ध्यति इयमस्य पत्नी। यज्ञसंयोगे एव तत्र पतिशब्दात् ङीपि सति पत्नी इति रूपं निसिद्ध्यति। यदा इत्थम् उच्यते इयमस्य पत्नी इति अत्र प्रयोगः कथं स्यात्? क्व तर्हि स्यात्? कुत्र? पत्नी संयाजाः। अत्र यत् यज्ञविषये तस्याः यदा संयोगः भवति तस्मिन् विषये पत्नी इति व्यवहारः भवेत्, अन्यत्र न भवितुमर्हेत्। यज्ञसंयोग इति पतिशब्दस्य विशेषणं मन्यते। तेन यत्र यज्ञवाचि समवधाने पतिशब्दः प्रयुज्यते तत्र पत्नी संयाजा इत्यादौ तत्रैव न त्वं स्यात्। पत्नी इति शब्दः प्रयुक्तः स्यात्, अन्यथा पति एव शब्दः प्रयुक्तः स्यात्। अत्र पत्नी संयाज शब्दः याग विशेषस्य वाचकः वर्तते। एवं रूपेण तथा भवति। उच्यते नैष दोषः। पति शब्दः अयम् ऐश्वर्यवाची, पति शब्दः अयम् ऐश्वर्यवाची वर्तते। सर्वेण च गृहस्थेन पंच महायज्ञाः निर्वर्त्याः यच्चादः सायं प्रातर् होम चरु पुरोडाशा निर्वपति तस्यासौ इष्टे। तात्पर्यं किमस्ति? येऽपि गृहस्थाः वर्तन्ते ते प्रतिदिनं तत्र नित्यकर्मतया पंचयज्ञान् कुर्वन्ति। पंचयज्ञाः निर्वर्त्याः। यदा सायं प्रातः होमः, चरुपोषादि निर्माणम्, एवं तत्र संध्यावन्दनादिकम्, एवं ज्ञानयज्ञः, जपयज्ञः, तपयज्ञः, एवं एते सर्वेपि यज्ञाः क्रियन्ते, पत्न्या सह एव क्रियन्ते। तो अत्र यतोहि पत्न्याः दाम्पत्योः सहाधिकारात् यज्ञकर्तृत्वात् ततः सम्बन्धात् यज्ञसंयोगः। तत्र पत्या सह पत्न्याः अपि कार्यं भवति प्रत्येकं यज्ञे। समाद्धेतोः अत्र ये गृहस्थाः सन्ति अथ च तत्र ते सर्वेपि ये भारतीयाः भारतीयसंस्कृत्यनुयायिनश्च सन्ति, येषां गृहे एते पंचयज्ञाः भवन्ति, तस्य स्त्रिया वर्तते, तस्य तेषु यज्ञेषु तत्र संयोगदानात् तत्र पत्नी इति व्यवहारः भवितुमर्हति। अतएव अत्र एतस्मिन् विषये नागेशभट्टः किञ्चित् लिखति। तत्प्रवृत्तिनिमित्तस्य ऐश्वर्यस्य इत्यर्थः। अत्र पतिशब्दः ऐश्वर्यवाची सर्वेण च गृहस्थेन पंचयज्ञ निवृत्ताः यच्चादा सायं प्रातः होम चरुपुरोडाशा निर्भवति तस्य अशौ इष्टे। तस्याः विषये अत्र पत्नी इति शब्दव्यवहारः भवति। सूत्रीयस्य च भावेन भावलक्षणम् इति सूत्रेण अत्र यज्ञसंयोग इत्यत्र सप्तमी वर्धते। ऐश्वर्यवाचिता तस्य प्रत्यासत्तत् निरूपितं तत्र वर्तमानात् पतिशब्दात् तादृशः अर्थः अत्र ज्ञायते। यज्ञ फल स्वर्गादि भोक्तृत्व रूपं यत् फलं तत्र यज्ञ स्वामित्वं तत्र भार्यायापि भवति, यजमानस्यापि भवति। एवं रूपेण तादृश संयोगः जायते। अग्रे तावत् उच्यते एवमपि तोषाजकस्य पत्नी इति न सिद्ध्यति। एक अयं प्रयोगः अत्र जातः। अतएव एतद् ध्यातव्यं वर्तते। पत्नी शब्दस्य यत्र यतोहि अस्माकं संस्कृतौ
तत्र द्विजातयः एते पञ्चयज्ञाः समन्त्रकाः क्रियन्ते कुर्वन्ति अथ च या एते पञ्चयज्ञाः द्विजातिभिः तत्र समन्त्रं तत्र क्रियन्ते अथ च ते तत्र तद्भिन्नाः ये सन्ति चतुर्थाः ते अमन्त्रकम् एतत् कार्यं कुर्वन्ति इति कृत्वा तेषां समेषामपि तत्र भार्याणां कृते पत्नी इति शब्दस्य व्यवहारः भारतवर्षे भवितुमर्हति किन्तु ये नास्तिकाः अथवा एतत् कर्म न पालयन्ति तेषां भार्याः विषये पत्नी शब्दस्य प्रयोगः यः भवति सः उपचारात् भवति अर्थात् साक्षात् न भवति इति धिया एव अत्र प्रश्नः कृतः वर्तते। एवमपि तुजकस्य पत्नी न सिद्ध्यति। तत्र तुजकस्य कृते किं स्यात् तदा उच्यते उपमानास्य पत्नी इव पत्नी इति अग्निसाक्षि पूर्वक पाणिग्रहणाश्रयात्। उपमानात् नाम अग्निसाक्षि पूर्वक पाणिग्रहणं यस्य भवति यस्याः स्त्रियः तस्याः कृते पत्नी इति व्यवहारः भवितुमर्हति इति कैयटः अपि अत्र प्रतिपादयति। अग्निसाक्षि पूर्वक पाणिग्रहणाश्रयात् पत्नी इव पत्नी इति रूपेण उपमानात् तथा व्यवहारः भवितुमर्हति। अतः द्विजातिषु अपि तेषां भार्याणां कृते साक्षात् पत्नीति व्यवहारः स्यात्। तदर्थं तैः सर्वैः तत्र पञ्चयज्ञाः ये विहिताः सन्ति तेषां परिपालनं यथाशक्ति करणीयम् इति अनेन सूच्यते। एवं एतस्य सूत्रस्य व्याख्यानम् अत्र जातम्। अग्रे तावत् सूत्रमस्ति विभाषासपूर्वस्य। विभाषासपूर्वस्य इति सूत्रस्य व्याख्यानात् पूर्वं भाष्यवेगः अत्र उच्यते। काशिका ग्रन्थे कीदृशः विचारत्र समागतः पत्युर्न इति वर्तते। अर्थात् पत्युर्नो यज्ञसंयोग इत्यस्मात् सूत्रात् पत्युर्न इत्यस्य अत्र अनुवृत्तिर्भवति। तो अत्र पतिशब्दः तत्र गृहीतः आसीत् पत्युर्न यज्ञसंयोगे। अत्र विभाषासपूर्वस्य शब्दान्तं यत् प्रातिपदिकं पतिशब्दान्तस्य प्रातिपदिकस्य सपूर्वस्य अनुसर्जनस्य तत्र अनुसर्जनम् अर्थात् तत्र विशेषण रूपेण न भवेत्। एवं तत्र स्त्रियां विषये तत्र वैकल्पिकः अत्र नकारादेशः ङीप् प्रत्ययश्च भवति। अतएव विभाषा नकारादेशः भवति। ङीप् तु लभ्यते एव ङीप् प्रत्ययस्तु भवत्येव। अतः अत्र विकल्पः वृद्धपतिः वृद्धपत्नी वृद्धस्य पत्नी इति वृद्धपति वृद्धा पतिः यस्य इति वृद्धपति यस्याः सा वृद्धपति वृद्धपत्नी स्थूलः पति यस्याः स स्थूलपति स्थूलापतिः एवं स्थूलपत्नी अत्र एवं रूपेण एते प्रयोगाः भवन्ति। अत्र वैकल्पिकः अत्र ङीप् नकारादेशश्च अप्राप्त विभाषेयम्। तत्र प्राप्तः एव नासीत् नकारादेशः तत्र अप्राप्तस्य नकारादेशस्य विधानम् अथ च ङीप् प्रत्ययस्य विधानम् अनेन सूत्रेण विभाषापूर्वस्य सूत्रेण गृहीतः। अतः अत्र अप्राप्त विभाषा वर्तते। अयज्ञ संयोगत्वात् यदि यज्ञ संयोगः नास्ति तथापि अयं व्यवहारः भवति इति कृत्वा अत्र अयज्ञ संयोगत्वात् अत्र प्राप्तिरेव नास्ति ङीप् प्रत्ययस्य नकारस्य अनेन तत्र तथा क्रियते। अतः अयज्ञ संयोगत्वात् अतएव अत्र पत्युर्ने इति वर्तते। यज्ञ संयोग इत्यस्य निवृत्ति विभाषासपूर्वस्य इति सूत्रेण भवति इति कथनस्य आशयः। सपूर्वस्य किं पतिरियं ब्राह्मणी ग्रामस्य। अत्र ग्रामस्य पतिः एवं रूपेण अत्र पृथक् पृथक् प्रयोगः। अर्थात् पतिशब्दः अत्र ग्रामपूर्वकः नास्ति अपि तु स्वतन्त्रः पतिशब्दः वर्तते इति कृत्वा अत्र कथं स्यात्। अतएव अत्र ग्रामस्य पतिरियं ब्राह्मणी ग्रामस्य अत्र पतिशब्दात् नुक् प्रत्ययः ङीप् प्रत्ययश्च भवति। अनेन इत्थं प्रतिपाद्यते काशिकाकारेण। अत्र विचारः भवति एतस्मिन् सूत्रे भाष्यदृष्ट्या कीदृशः विचारः अस्ति तावदुच्यते। पत्युः सपूर्वादुपसर्जन समास उपसंख्यानम्। पत्युः सपूर्वात् उपसर्जन समासः उपसंख्यानम्। तो पत्युः सपूर्वात्
पत्युः उपसर्जन समासे उपसंख्यानं कर्तव्यम्। उपसर्जन समासे अर्थात यत्र बहुव्रीहि समासः तत्र उपसर्जन समासः भवति। अर्थात अतः समस्तः शब्दः कस्यचित् विशेषणं जायते, कस्यचित् कस्याश्चित् वा, अत्र कस्याश्चित् विशेषणं भवति, अतएव उपसर्जन समासः तत्र। यथा वृद्धः पतिः यस्य, स्थूलः पतिः यस्य एव रूपेण अत्र स्थूलपति शब्दः वृद्धपति शब्दः उपसर्जनः भवति, अर्थात विशेषणं भवति। अतः तत्र विकल्पेन अत्र ङी प्रत्ययः तकारस्य नकारस्य भवति। तेन वृद्धपत्नी वृद्धपतिः स्थूलपत्नी स्थूलपतिः इति प्रयोगद्वयं सिद्ध्यति। अत्र कथं भवति कार्यमेतत् उच्यते वचनात् भविष्यति। अत्र वचनेन विभाषापूर्वस्य इति वचनेन भविष्यति। अस्ति वचने प्रयोजनम् अस्ति। किं प्रयोजनं वर्तते? आशापतिः आशापत्नी एवं आशापतिः यस्य इति आशापतिः आशापत्नी एव रूपेण प्रयोगः दृश्यते। तेन इत्थं ज्ञातुं शक्यते। अग्रे तावत् उच्यते सिद्धं तु पत्युः प्रातिपदिक विशेषणत्वात्। उच्यते एतत् सिद्धं। कथं सिद्धं? पत्युः प्रातिपदिक विशेषणत्वात्। यतो हि ज्ञाप् प्रातिपदिकात् इति सूत्रात् अत्र प्रातिपदिकात् इत्यस्य अधिकारः वर्तते। ज्ञाप् इत्यस्य अधिकारः स्त्री प्रत्ययेषु न भवति। तत्र अनुपयोगित्वात्। अतः पत्युः प्रातिपदिक विशेषणत्वात् अत्र पतिशब्दः प्रातिपदिकस्य विशेषणं भवति। सिद्धं तु पत्युः प्रातिपदिक विशेषणत्वात्। नैवं विज्ञायते अस्ति अस्मात् पतिशब्दात् पूर्वः सोऽयं सपूर्वः। अस्मात् पतिशब्दात् पूर्वः कश्चन अस्ति इति रीत्या तत्र पतिशब्दः सपूर्वः भवति, एवं नास्ति। सपूर्वात् पतिशब्दात् अनुपसर्जनात् इत्यपि भवितुमर्हति। कथं तर्हि? अस्ति अस्मिन् प्रातिपदिके पूर्वं तदिदं सपूर्वं। सपूर्वात् प्रातिपदिकात् अपत्यन्तात् अनुपसर्जनात्। अस्ति अस्मिन् प्रातिपदिके पूर्वं तदिदं सपूर्वम्। अस्ति अस्मिन् प्रातिपदिके पूर्वं यत् अस्ति तत् सपूर्वं वर्तते। तस्मात् सपूर्वात् प्रातिपदिकात् पत्यन्तात् अनुपसर्जन एवं रूपेण अनुपसर्जन विषये तत्र कार्यं भवितुमर्हति। अतएव काशिकाग्रन्थे अनुपसर्जनात् इत्युक्तं वर्तते। एवं रीत्या एतस्य सूत्रस्य व्याख्यानं तत्र भाष्यग्रन्थे कृतं वर्तते। यतो हि अत्र किञ्चित् अन्यदीयं कार्यं विद्यते इति कृत्वा अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारत।